शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः सर्वोपरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। आम् इदानीं श्रूयते महोदय। अस्तु अद्य समस्या अस्ति तथापि पश्यामः। पूर्वश्लोकस्य पूर्वमन्त्रस्य स्मरणं कुर्मः अनन्तरम् अग्रे गच्छामः। शतायुषः पुत्रपौत्रान् वृणीष्व शतायुषः पुत्रपौत्रान् पुनीष्व वृणीष्व बहून् पशून् हस्तिहिरण्यमश्वान् बहून् पशून् हिरण्यमश्वान् मेर्महदायतनं वृणीष्व भूमे महदायतनं वृणीष्व बहु स्वयं च जीव शरदो यावदिच्छसि स्वयं तत्र यमराजः नचिकेतसं प्रति बहुविधं प्रलोभनं दर्शयति, परन्तु नचिकेतसः मुखे कश्चनपि प्रतिभावः न दृश्यते। अतः एकमपि प्रतिभावम् अपश्यन् यमः कदाचित् मृत्युलोकस्य एव अहं वैभवं सुखं सर्वं सूचितवान्, अतः एतस्य प्रभावः नास्ति, स्वर्गलोकस्य दिव्यं वैभवं सुखमपि एकवारं प्रदर्शयामि, सम्भवतः नचिकेता तदङ्गीकुर्यात् इति बुद्ध्या इदानीम् इतोपि अधिकं प्रलोभनं दातुं सः प्रयतते।
अग्रिममन्त्रद्वारा एतत्तुल्यं यदि मन्यसे वरम् तत्तुल्यं यदि मन्यसे वरम् वृणीष्व वित्तं चिरजीविकाञ्च चिरजीविकाञ्च महाभूमौ नचिकेतस्त्वमेधि महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि कामानां त्वा कामभाजं करोमि एतदपि उक्तं तेन तथापि नचिकेतसः मुखस्य तादृशः कश्चन प्रतिभावः न दृष्टः। पुनः अग्रे अपि यमराजः वदति एतावत् पर्यन्तं मया अस्माभिः पठितमासीत् पूर्वं। पुनः अपि सः अग्रे प्रलोभनं दर्शयन् अस्ति। ये ये कामा दुर्लभामर्त्यलोके ये कामालभमर्त्यलोके सर्वान् कामान् छन्दतः प्रार्थयस्व इमा रामाः सरथाः सतूर्या न हीदृशा लम्भनीया मनुष्यैः आभिर्मत्प्रत्ताभिः परिचारयस्व नचिकेतो मरणं मानुप्राक्षीः नचिकेतो ये कामाः मर्त्यलोके दुर्लभाः एकवारं पदच्छेदमपि पश्यामः। ये कामाः दुर्लभाः मर्त्यलोके सर्वान् कामान् छन्दतः प्रार्थयस्व इमाः रामाः सरथाः सतूर्याः न हि ईदृशाः लम्भनीयाः मनुष्यैः आभिः मत्प्रत्ताभिः परिचारयस्व नचिकेतः मरणं मा अनुप्राक्षीः। अन्वयं पश्यामः। ये कामाः मर्त्यलोके दुर्लभाः तान् कामान् अतः सर्वान् कामान् छन्दतः प्रार्थयस्व ईदृशाः सरथाः सतूर्याः रामाः हि इमाः मनुष्यैः न लम्भनीयाः मत्प्रत्ताभिः आभिः परिचारयस्व हे नचिकेतः मरणं मा अनुप्राक्षीः इति अन्वयः। एकैकस्य शब्दस्य अर्थं पश्यामः, पश्चात् मंत्रस्य अर्थं पश्यामः। ये कामाः, कामाः नाम इच्छाः, याः इच्छाः कामनाः मर्त्यलोके अर्थात भूलोके पृथिव्यां दुर्लभाः इत्युक्ते अप्राप्याः अलभ्याः
तान् सर्वान् अर्थात ताः सर्वाः इच्छाः कामनाः कामान् अर्थात इच्छाः कामान् पुल्लिंगे अस्ति इच्छाः स्त्रीलिंगे अस्ति इच्छाः छन्दतः छन्दतः अर्थात स्वतंत्रतया यथेष्टं यथा इच्छति तथा तदनुगुणं प्रार्थयस्व प्रार्थयस्व अर्थात स्वीकुरु याचस्व ईदृशाः ईदृशाः इत्युक्ते असामान्याः सर्वत्र अलभ्याः इति सरथाः रथेन सहितं सरथं रथेन सहिताः विशेषणत्वेन अस्ति अत्र रमाः इति तासां विशेषणमस्ति रामाः अतः सरथाः रामाः इति सरथाः रथसहिताः इत्यर्थः सतूर्याः तूर्यम् इत्युक्ते वाद्यं वाद्यसहितम् अतः सतूर्याः वाद्यसहिताः वाद्ययन्त्रादिसहिताः इत्यर्थः रामाः अर्थात रमयन्ति याः सर्वान् इति ताः रामाः इत्युक्ते अप्सरसः हि एव यतः इमाः एताः अर्थात मया उक्ताः रामाः इत्यादयः मनुष्यैः मानवैः न लम्भनीयाः अप्राप्याः प्राप्तुम् अशक्याः मत्प्रत्ताभिः आभिः मत्प्रत्ताभिः इत्युक्ते मत्प्रेषिताभिः अहमिदानीं प्रयच्छन्नस्मि आभिः इत्युक्ते अप्सरप्रभृतिभिः अप्सरसपृथिभिः अप्सरसः सन्ति इदानीं ताः एताभिः परिचारयस्व परिचारयस्व इत्युक्ते परिचर्या सेवा सेवां कारय इत्यर्थः परिचर्यां कारय नचिकेतः संबोधने अस्ति अर्थात हे नचिकेतः मरणं मा अनुप्राक्षीः मरणम् इत्युक्ते मरण विषयकं येयं प्रेते विचिकित्सा इति यत् उक्तं तत् तद्विषयकं मा अनुप्राक्षीः मा अनुप्राक्षीः इत्युक्ते मा पृच्छ मा विचारय तद्विषयकी याचना मास्तु इत्यर्थः इति अर्थः सामान्यतः एकवारं मन्त्रस्य सामान्यमर्थं दृष्ट्वा अनन्तरं भाष्यं पश्यामः यमराजः यमराजः नचिकेतसं प्रति यत् वदन् अस्ति अतः परीक्षा अस्ति खलु परीक्षायां सामान्याः प्रश्नाः सन्ति यदि सामान्यैः प्रश्नैः कार्यं न भवति तर्हि इतोपि कठिनाः प्रश्नाः अतः विविधरीत्या भवति कदाचित् प्रश्नपत्रं दत्त्वा भवति कदाचित् सर्वे सामूहिकतया मिलित्वा कुर्वन्ति कदाचित् अन्ततो गत्वा एकः कश्चन परीक्षणं करोति अत्र तु यमराजः सर्वविधं परीक्षणं कर्तुं प्रयतते यतः आत्मज्ञानप्रदानस्य विषयः अस्ति सामान्यः विषयः नास्ति सामान्यः विषयः नास्ति इत्युक्ते सामान्यतया अवगन्तुं न शक्यते न अवगच्छति चेत् वक्तुं प्रयोजनं नास्ति किमपि एतत् तथा नास्ति अहं वदन्नस्मि शृणोतु अहं वदन्नस्मि शृणोतु इति कथनेन कोऽपि शृणोति अवगच्छति इति प्रयोजनं तु सिद्धं न भवति प्रयोजनमनुद्दिश्य मन्दोऽपि न प्रवर्तते अत्र तु देवः अस्ति ईश्वरः साक्षात् यमराजः तदपि विषयः अपि गभीरः विषयः अस्ति अतः सः सम्यक्तया परीक्षणं करोति एतदर्थम् एतावता तु यदुक्तं तत्सर्वं तु अप्रत्यक्षमासीत् तस्य इत्युक्ते
एवं विषयाः भवितुम् अर्हन्ति। भूमेः राजा भवतु उत पुत्रपौत्रान् प्राप्नोतु इत्यादिकम्। इदानीं तु यमस्य सभा अस्ति, सभायां सर्वे विद्यमानाः सन्ति, तत्र अप्सरसः अपि सन्ति, तासाम् उपस्थितिः अस्ति, गन्धर्वाः सन्ति, सङ्गीतज्ञाः सन्ति, मनोरञ्जननिमित्तमपि पर्याप्तं साधनमस्ति, बहवः अनुचराः सेवां कुर्वन्तः सन्ति, सा अनुचर्या अपि दिव्या अस्ति, दिव्यलोकस्य अस्ति, सामान्या नास्ति। नचिकेतसः पुरतः विद्यमानमपि अस्ति, अतः एतत् सर्वं दृष्ट्वापि मनसि परिवर्तनं भवितुम् अर्हति इति धिया इति विचिन्त्य यमराजः तत्र वदति। यद्यपि तस्यापि प्रभावः न भवति, नचिकेताः बहु सम्यक् तत्र उत्तरति, वयम् अग्रे पश्यामः। ये कामाः दुर्लभाः मर्त्यलोके, अर्थात मनुष्यलोके यद्यपि मया सर्वम् उक्तं, परन्तु तत्सर्वं प्राप्तुं न शक्यते। तादृशं किम् इत्युक्ते स्वर्गलोके यदस्ति, स्वर्गलोकस्य सर्वविध विषयं सुखमहं दातुं शक्नोमि, तत्सर्वं भवान् प्राप्तुं शक्नोति, सुखेन स्वीकर्तुं शक्नोति, अहं दातुं समर्थः अपि अस्मि। तान् भवान् निस्सङ्कोचतया स्वीकरोतु, सङ्कोचः मास्तु। मनोरञ्जनार्थम् इमाः अत्र सन्ति विद्यमानाः, ताः स्वीकरोतु, सङ्कोचः मास्तु, यदिच्छति स्वीकरोतु। परन्तु भवतः एषः यः प्रश्नः, एषा या याचनारूपप्रश्नः अस्ति, तत् त्यजतु, तत्तु मम कृते एव त्यजतु, तदहमेव तद्विषये चिन्तयामि, भवान् मास्तु एव इति सः तत्र वदति। एतस्य मन्त्रस्य अर्थः भाष्यं पश्यामः। ये कामाः प्रार्थनीयाः दुर्लभाश्च मर्त्यलोके सर्वान् तान् कामान् छन्दतः इच्छातः प्रार्थयस्व च इमाः दिव्याः अप्सरसः रमयन्ति पुरुषानिति रामाः सह रथैः वर्तन्ते इति सरथाः चतुर्याः सवादित्राः ताश्च न हि लम्भनीयाः प्रापणीयाः ईदृशाः एवं विधाः मनुष्यैः मर्त्यैः अस्मदादिप्रसादमन्तरेण आभिः मत्प्रत्ताभिः मया दत्ताभिः परिचारिणीभिः परिचारयस्व स्वात्मानं पादप्रक्षालनादि शुश्रूषां कारय आत्मनः इत्यर्थः।
आत्मानं पादप्रक्षालनानि आत्मनः यतः नचिकेतः नचिकेतः मरणं मरणसम्बद्धं प्रश्नं मरणं मरणसम्बद्धं प्रेते अस्ति नास्तीति प्रेते काकदन्तपरीक्षारूपं काकदन्तपरीक्षारूपं मा अनुप्राक्षीः मा एवं प्रष्टुमर्हसि मा अर्हसि ये कामाः प्रार्थनीयाः दुर्लभाश्च मर्त्यलोके, अर्थात प्रार्थयितुं योग्यं यदस्ति तत् ताः कामाः कामनाः अथवा ते कामाः। कामः इति पुल्लिङ्गे चेत् कामान् कामाः, कामाः इति स्त्रीलिङ्गेऽपि भवति, कामनाः इति तत्रापि भवेत्। विषयाः इति संदर्भे पुल्लिङ्गे कामाः। ये विषयाः, यान् यान् विषयान् प्रार्थयितुम् इच्छति प्रार्थनीयाः, मर्त्यलोके प्राप्तुं न शक्यन्ते तादृशाः, अतः दुर्लभाः। सर्वान् तान् कामान् छन्दतः अर्थात इच्छातः प्रार्थयस्व। अर्थात भवान् यदिच्छति मर्त्यलोक संबद्धं यदस्ति संबद्धं तद् मया उक्तं, तत्र इतोपि यत् किमपि अस्ति प्राप्तुं शक्नोति। प्रायः मनुष्यैः यत् इच्छितं भवति, इष्टं भवति, तत् सर्वं मया उक्तमस्ति, तावत् सर्वं भवान् स्वीकर्तुं शक्नोति। इतोपि भवतः मनसि अस्ति मृत्युलोक संबद्धं तु सर्वं प्राप्तुं शक्नोति, परन्तु स्वर्गिकं यदि किमपि अस्ति भवतः मनसि तदपि भवान् स्वीकर्तुं शक्नोति। तावदेव न, इदानीं भवान् यमलोके अस्ति, मम सभायाम् अस्ति, अत्रापि भवान् द्रष्टुं शक्नोति। अत्र यद्यपि मर्त्यलोकेऽपि सभा भवति, तत्रापि नृत्याङ्गनाः भवन्ति, परन्तु ताः दिव्याः न भवन्ति। अत्र तु स्वर्गलोकस्य सन्ति, दिव्याः सन्ति। एतादृशाः बहवः परिचारिकाः सन्ति, तान् स्वीकर्तुं शक्नोति। अतः किञ्च इमाः, इमाः इति मन्त्रस्य शब्दः अस्ति। इमाः इत्युक्ते दिव्याः। काः? अप्सरसः। रामाः इत्युक्ते किं? तदर्थं रमयन्ति पुरुषान् इति। रामाः यान् पुरुषान् सर्वान् रमयन्ति, मनोरञ्जनं कारयन्ति इत्यर्थः। ताः रामाः। सरथाः इत्युक्ते किं? सह रथैः वर्तन्ते इति सरथाः। अर्थात् ताः सर्वाः अहं ददामि, भवान् कथं नयति? भवतः पुनः चिन्ता भवति, बस बुक करणीयं भवति, ट्रेन बुक करणीयं भवति, फ्लाइट बुक करणीयं भवति, किं करणीयं चिन्ता मास्तु। अहं रथसहितम्, अर्थात् ते रथाः अपि दिव्याः सन्ति, आकाशमार्गेण गन्तुं समर्थाः रथाः सन्ति। रथसहितं भवतः काचित् अपि चिन्ता करणीया न भवेत्। तथा रथसहितं सर्वाः एताः प्रेषयामि अहं। सरथाः। तावदेव न, मृत्युलोकस्य वाद्यं तदपि दिव्यं तु न भवति, अतः दिव्यं वाद्यं चेत् स्वरः अपि दिव्यः। किञ्चित् प्रयत्नं करोति, उत्तमं स्वरं प्राप्नोति। दिव्यकण्ठः, दिव्यं वाद्यं, दिव्यस्वराः, दिव्याः गायिकाः, नर्तक्यः, ये वाद्यं वादयन्ति, वादकाः, तान् सर्वान् अपि, तेऽपि सर्वेऽपि दिव्याः, तान् सर्वान् अपि स्वीकरोतु इत्यर्थः। अतः
सतूर्याः सतूर्याः इत्युक्ते सवादित्राः वादित्राः इत्युक्ते वादनं कुर्वन्ति ते वादित्राः वादित्रि वादित्राः यन्त्रं वादयन्ति ते तान् सर्वान् अपि भवान् स्वीकर्तुं शक्नोति एते सर्वे मनुष्यलोके अलभ्याः सन्ति अतः नहि लम्भनीयाः नहि लम्भनीयाः इत्युक्ते न प्रापणीयाः कुत्र मनुष्यलोके ईदृशाः एवं विधाः मनुष्यैः अर्थात मर्त्यैः मर्त्यलोके ये सन्ति तैः न शक्यन्ते ते कथं प्राप्तुं शक्नुवन्ति यदि अस्माकं कृपा अस्ति तर्हि अतः अस्मत्प्रसादमन्तरेण अस्माकं कृपा अस्ति चेदेव प्राप्तुं शक्नुवन्ति अन्यथा न शक्नुवन्ति इत्यर्थः एतत् सर्वं स्वीकरोतु नचिकेतः नय आभिः मत्प्रत्ताभिः मया दत्ताभिः परिचारिणीभिः परिचारयस्व परिचारयस्व इत्युक्ते आत्मानं पाद प्रक्षालनादि शुश्रूषां कारय अर्थात भवतः पाद प्रक्षालनादि सर्वविध शुश्रूषान्ताः करिष्यन्ति नय इत्यर्थः परन्तु हे नचिकेतः मरणं मरण संबद्धं प्रश्नं कः प्रश्नः येयं प्रेते विचिकित्सा मनुष्ये इति अतः प्रेते सति मनुष्ये प्रेते सति पुनः आत्मा अस्ति नास्ति इति यः प्रश्नः सः प्रश्नः कीदृशः अस्ति भगवान् शंकराचार्यः वदति काकदंत परीक्षा इव काकदंत परीक्षा इत्युक्ते काकानां कति दन्ताः भवन्ति वृथा एव परीक्षणं खलु अतः एवमेव मरण विषये अपि गच्छन्ति भवति न भवति प्रश्नस्य किं महत्त्वमिति अतः काकदंत परीक्षणमिव परीक्षारूपं प्रश्नं मा अनुप्राक्षीः एवं मा प्रष्टुमर्हसि प्रष्टुं न शक्नोति व्यर्थमस्ति इत्यर्थः एवम् उक्तम् अर्थात यमराजेन परीक्षा संबद्धं यावत् चिन्तितम् अथवा यत् स्फुरितं तत्सर्वमपि सः पृष्टवान् एव इतः परं नचिकेतसा वक्तव्यं भवति अतः नचिकेताः अग्रे उत्तरं कथं वदति विवेकपूर्वकम् उत्तरम् अस्ति शब्दान् अपि बहु उत्तमरीत्या चित्वा सः वदति अन्यथा अपि कोऽपि अर्थं स्वीकर्तुं न शक्नोति तथा यद्यपि बालः प्रौढानाम् अपेक्षया अपि उत्तमम् उत्तरं सः वदति कथमिति अग्रे पश्यामः प्रथमं संगतिः एवं मृत्युना प्रलोभ्यमानोऽपि एवं मृत्युना प्रलोभमानोऽपि नचिकेता नचिकेता महाह्रदवदक्षोभ्य आह एवं मृत्युना एवं अर्थात इत्थम एवं प्रकारेण कथं सः प्रलोभनं कृतवान् किं किम् उक्तवान् तया दृष्ट्या अर्थात बालः अपि नचिकेताः दिव्यानुभवेन एव इवभिः अनुभाव्यम् अर्थं तादृशं यत् अर्थं तादृशाः विषयाः ये प्रौढाः अनुभवन्ति तदपि सः सम्यक्तया अवगच्छन् मृत्युना यदुक्तमासीत् तस्य पुरतः सः उत्तमरीत्या तस्य उत्तरं वदति अतः मृत्युना प्रलोभ्यमानः अपि यमराजेन यद्यपि बहुविध प्रलोभनं कृतं यमराजद्वारा प्राप्य प्रलोभः सः अपि
नचिकेताः किञ्चित् अपि विचलनम् अकृत्वा महाह्रदवद् अक्षोभ्य, यथा महाकासारः भवति, महासरोवरः, महासरोवरे यदा जलमस्ति तदा कश्चन यदि पाषाणखण्डं क्षिपति अथवा किञ्चित् बृहत् पाषाणमपि क्षिपति तदा तस्मिन् जले प्रतिक्रिया न भवति। कश्चन महागजः जलं प्रविश्य शुण्ड्या यदि जले ताडनमपि करोति तथापि तस्मिन् सरोवरे जलं केवलं तत्र एव कंपनं प्राप्नोति, सरोवरस्य कंपनं न भवति, सरोवरं कंपयितुं न शक्नोति। तद्वत् नचिकेतसः अपि यमराजा यावदपि उक्तवान् परन्तु नचिकेतसः मनसि किञ्चिदपि तस्य प्रभावः नाभूत् इत्यर्थः। इत्युक्ते प्रलोभयितुं यावत् वक्तुं शक्यते स्म तावत् सर्वं यमराजः प्रयत्नं कृतवान्। नचिकेताः यद्यपि बालः परम् अत्यन्तं धैर्यशाली विवेकी च, लोक परलोक सुख वैभवं प्रति मनसि न किञ्चिदपि विकारं प्राप्तवान् सः, तस्य मनसि किञ्चिदपि विकारः न उत्पन्नः। सः विवेकपूर्वकम् इदानीम् उत्तरं वदति। अग्रिमं मन्त्रं पश्यामः। स्वभावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः सर्वे अपि सर्वं जीवितमल्पमेव अपि तवैव वाहास्तव नृत्यगीते स्वभावः अर्थात श्वः अभावः स्वभावः मर्त्यस्य यत् अंतक एतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितम् अल्पम् एव तव एव वाहाः तव नृत्यगीते इति पदच्छेदः। अन्वयं पश्यामः। हे अंतक यदेतत् मर्त्यस्य स्वभावाः जीवितम् अपि सर्वं अल्प तव वाहाः नृत्यगीते च तव एव इत्यर्थः। भवतु इति क्रिया तत्र अध्याहर्तव्या। हे अंतक, हे अंतक इत्युक्ते हे यमदेव, हे यमराज, यदेतत् एतत् यत् भवता उक्तम् इत्यर्थः। मर्त्यस्य, मर्त्यस्य मनुष्यलोक संबद्धं यदस्ति अर्थात् मानवानां मनुष्याणां स्वभावाः अर्थात् श्वः एतस्य किं भविष्यम् सर्वेन्द्रियाणां सर्वेषाम् इन्द्रियाणां सर्वेन्द्रियाणां तेजः नाम प्रकाशः, प्रकाशः इत्युक्ते सामर्थ्यम्, इन्द्रियाणां प्रकाशार्थात् इन्द्रियाणां सामर्थ्यं, विषयं प्रकाशयितुं प्रकाशः इत्युक्ते सामर्थ्यं, जरयन्ति, जरयन्ति अर्थात् नाशयन्ति,
जीवितमपि इत्युक्ते आयुष्यमपि यावत् जीवति सः तदेव जीवितम् आयुष्यं सर्वं सम्पूर्णम् अल्पमेव न्यूनमेव न अधिकमित्यर्थः तव भवतः वाहाः वाहाः इत्युक्ते वाहनं तदेव वाहाः रथादिवाहनानि इत्यर्थः नृत्यगीते नृत्यं च गीतं च नृत्यगीते अर्थात् अप्सरादिसहितं मनोरञ्जनं यदस्ति तदेव नृत्यं गीतम् इत्यादिकं सर्वं तव एव इत्युक्ते भवतः एव भवतः इत्युक्ते भवते एव शोभते भवान् ईश्वरः अस्ति भवान् मनोरञ्जनं करोतु मम एतस्य कापि आवश्यकता नास्ति इत्यर्थः भवतः एव भवतु एवम् अर्थः अपि बहु सरलः अस्ति सामान्यः अस्ति इत्युक्ते ये विषयाः सन्ति ते विषयाः कति दिनानि सुखं दातुं शक्नुवन्ति एतस्य लोकस्य वा स्वर्गलोकस्य वा विषयाः सर्वे अत्यल्पाः एकं कदाचित् एकमेव विषयं प्राप्नोति एकमेव मुखं दृष्ट्वापि जनाः जामिताः भवन्ति एकविधमेव आइस्क्रीम कति दिनानि खादति सः गृहे एकसमानं भोजनं कृत्वा जनाः वदन्ति पर्याप्तम् अभवत् किञ्चित् बहिर्गच्छामः सामान्यं पश्यामः चेत् एवमस्ति अस्तु मर्त्यलोके तु किमस्ति एकदिनं दिनद्वयमेव भोजनं तु इतोपि अर्धं दिनमेव तिष्ठति द्वितीयदिने नष्टं भवति केचन विषयाः सन्ति दिनाभ्यन्तरे नष्टाः पुष्पादिकं नष्टं भवति शीघ्रं केचन विषयाः सन्ति सप्ताहं 10 दिनानि भवन्ति एकं वाहनमपि आनीतं चेत् कतिचन दिनानि बहु सम्यक्तया रक्षणं कुर्मः पश्यामः अनन्तरं स्वच्छतां कर्तुमपि समयः न भवति समयः इत्युक्ते अस्माकम् इच्छा न भवति तत् कर्तुम् एकं तु विषयः अपि वस्तु अपि तथा न तिष्ठति यथा आरम्भे भवति अस्माकं मनसि अपि तथा न तिष्ठति यथा आरम्भे भवति इत्युक्ते सर्वेषां विषयाणां मर्यादा सीमितत्वम् अत्र सूचयति विषयाः एतस्य लोकस्य वा मृत्युलोकस्य चेत् शीघ्रं नष्टं भवति स्वर्गलोकस्य चेत् शीघ्रं नष्टं न भवति तदपि कष्टमेव एकं द्वितीयः अंशः कः इत्युक्ते एतेषां विषयाणाम् उपभोगेन इन्द्रियाणां सामर्थ्यं तु गच्छति इन्द्रियाणां तेजः गच्छति इदानीमपि उपनेत्रं विना द्रष्टुं कष्टमस्ति मम इत्युक्ते इन्द्रियम् एतदेकम् इन्द्रियमेव उपनेत्रमपि एवं पश्यामः चेत् का स्थितिः भवति सर्वेषाम् इन्द्रियाणां तेजः अपि गच्छति कदा पर्यन्तं विषयभोगः करणीयः सोऽपि एकः विषयः विषयं भोक्तुं जिह्वा अपि कार्यं न करोति वक्तुं वागेन्द्रियमपि कार्यं न करोति द्रष्टुं चक्षुरिन्द्रियस्यपि सामर्थ्यं गच्छति अतः एतत् सर्वं पश्यामः चेत् किम् तदेव अत्र नचिकेताः वदन्नस्ति एते सर्वेपि विषयाः कथं सन्ति शोभावाः सन्ति मनुष्याणां कृते एते सर्वेपि विषयाः तु अद्य सन्ति श्वः न भविष्यन्ति इति अस्ति इन्द्रियाणामपि विषये भवान् यद् वदन्नस्ति तदपि तेषामपि सामर्थ्यं नष्टं भवति अपि च एतत् सर्वं कदा पर्यन्तं जीवति चेत् न जीवति चेत् किं भवति कति दिनानि जीवति किमपि निश्चितं नास्ति तत् सर्वमपि
अल्पमेव इति भवता यदुक्तम्। अतः एतत् सर्वं स्वीकृत्य अहं ममेव हानिं करोमि खलु। मम एव इन्द्रियाणि नष्टानि भविष्यन्ति, मम एव ज्ञानसामर्थ्यं न्यूनं भविष्यति, बहिर्मुखतां प्राप्य मम एव मनः मम एव बुद्धिः आन्तरिकी न भविष्यति, अन्तर्मुखता मया एव न प्राप्यते। एतत् सर्वं स्वीकृत्य अहं किं करिष्यामि? अहं मम एव नाशनं करिष्यामि खलु। अतः हे यमदेव, एतत् सर्वं भवतः कृते एव मुबारक, भवान् एव स्वीकरोतु। भवान् सम्यक् नृत्यं गीतं सर्वं शृणोतु, सर्वं भवते भवतु, मम कापि आवश्यकता नास्ति। मम का आवश्यकता अस्ति? यत् मया पृष्टं तदेव भवता दातव्यम् इति। एवं तात्पर्यमस्ति। बहु सरलमस्ति, शीघ्रमेव भाष्यमपि समाप्तं भविष्यति। पश्यामः। शोभावाः वह भविष्यन्ति न भविष्यन्ति वा इति सन्दिह्यमानः एव भविष्यन्ति येषां भावः भवनं त्वया उपन्यस्तानां भोगानां ते शोभावाः त्वया किं च मर्त्यस्य मनुष्यस्य अन्तक हे मृत्यो यदेतत् सर्वेन्द्रियाणां तेजः यदेतत् तत् जरयन्ति अपक्षयन्ति तत् जरयन्ति अपक्षयन्ति अप्सरसः प्रभृतयः हि भोगाः प्रभृतयो भोगाः अनर्थाय एव एते धर्म वीर्य प्रज्ञा तेजो यश प्रभृतीनां क्षपयितृत्वात् यां चापि दीर्घजीविकां त्वं दित्ससि तत्रापि शृणु सर्वं यत् ब्रह्मणः अपि जीवितम् आयुः आयुः अल्पमेव किमुत अस्मदादि दीर्घजीविका अतः तव एव तिष्ठन्तु वाहाः रथादयः तथा नृत्यगीते च बहु सरलमस्ति। शोभावाः इति पदं भगवान् बोधयति। श्वः भविष्यन्ति न भविष्यन्ति वा, श्वः भविष्यन्ति वा न भविष्यन्ति वा इति सन्दिह्यमानः। इति सन्दिह्यमानः इत्युक्ते विषयः। इति सन्दिह्यमानः विषयः यस्मिन् विषये एवं सन्देहः अस्ति, कदा पर्यन्तं स्थास्यन्ति, श्वः सन्ति न वा इति। एवं येषां भावः, भावः इत्युक्ते किं? भवनं, येषां स्थितिः, ते विषयाः, तेषां स्थितिः श्वः भवेत् उत न भवेत् इति। के विषयाः? त्वया उपन्यस्तानां भोगानां। भवान् यान् भोगान् इदानीम् उपस्थितवान्, एतत् स्वीकरोतु, तत् स्वीकरोतु, तत् स्वीकरोतु, तत् स्वीकरोतु, किं किम् उक्तवान्? सर्वमपि किमस्ति? भोगः एव। एतेषां सर्वेषां भोगानां स्वः स्थितिः कथमस्ति? सन्ति न सन्ति इत्येव अस्ति। अर्थात्
तेषां कः अर्थः इत्युक्ते शोभावाः इत्युक्ते येषां विषयाणां किञ्चिदपि ग्यारण्टी नास्ति, किमपि वक्तुं न शक्यते इति एकं। किं च द्वितीयं, द्वितीयं किं, मर्त्यस्य मनुष्यस्य अन्तक, अन्तक इत्युक्ते अन्तं करोति इति अन्तकः। अन्तकः इत्युक्ते मृत्युदेवता यमराजः। हे मृत्यो, यदेतत्, यदेतत् इत्युक्ते एते ये विषयाः भवद्भिः दातुम् अत्र उक्ताः, प्रलोभनेन प्रदर्शिताः ते विषयाः, एतेषां कः प्रभावः, सर्वेन्द्रियाणां तेजः। सर्वेन्द्रियाणां तेजः इत्युक्ते सर्वेषाम् इन्द्रियाणां सामर्थ्यं। जरयन्ति, जरयन्ति इत्युक्ते अपक्षयन्ति, नाशयन्ति इत्यर्थः। के ते विषयाः, अप्सरसः प्रभृतयः, अप्सरः प्रभृतयः हि भोगाः। एते सर्वेपि विषयाः भोगाः, एतेषां प्रयोजनं किमस्ति, अनर्थमेव अस्ति। एते सर्वेपि अनर्थाय एव, अनर्थाय इत्युक्ते जीवनं नाशयितुम् एव सन्ति, पुण्यप्रदानाय न सन्ति, आत्मज्ञानाय भवितुं न शक्नुवन्ति। आत्मज्ञानम् एव अर्थः। अर्थः इत्युक्ते प्रयोजनं। सर्वेषां जीवानां मुख्यं प्रयोजनमस्ति मोक्षपुरुषार्थः। मोक्षपुरुषार्थः एव अर्थः इति प्रयोजनम् इति उच्यते। मोक्षपुरुषार्थप्राप्तिः नास्ति चेत् तद्विहाय अन्यद् यत्किमपि अस्ति तत्सर्वं किमस्ति, अनर्थमेव, अनर्थकम्। अतः अनर्थाय एव इत्यर्थः। किं किं, धर्मः, वीर्यं, प्रज्ञा, तेजः, यशः प्रवृत्तीनाम् इत्युक्ते इत्यादीनाम्, एतेषां सर्वेषामपि क्षपयितृत्वात्, क्षपयितृत्वात् इत्युक्ते क्षपयन्ति, नाशयन्ति इत्युक्तः, व्यर्थं कुर्वन्ति, नाशयन्ति इति तात्पर्यम्। यां च अपि, यमराजेन अन्यदपि उक्तमासीत्, किं, यावदिच्छति जीवतु एतस्मिन् लोके दीर्घजीविकामपि ददामि। यां च दीर्घजीविकां त्वं दित्ससि, दित्ससि अर्थात् दातुमिच्छसि इति दित्ससि। दीर्घजीविकां भवान् यां दातुमिच्छति तस्मिन् विषये अपि शृणोतु। हे प्रभो, स्वामिन्, गुरुदेव, शृणोतु। सर्वं यद्, एतत् सर्वमपि, दीर्घजीविका अपि, अत्र कथं चिन्तयति नचिकेता। बहु उत्तम वाक्यप्रयोगः अस्ति। ब्रह्मणः अपि जीवितम् इत्युक्ते आयुः अल्पमेव। ब्रह्मा जी यः सृष्टिकर्ता अस्ति तस्यापि आयुः कियत्, सोऽपि एकस्मिन् दिने मरणं प्राप्नोति खलु। तया दृष्ट्या 100 वर्षाणि तस्य, अस्माकं दृष्ट्या 100 वर्षाणि अस्माकं। लोकदृष्ट्या कालभेदः भवतु, परन्तु सः अपि मरणं तु प्राप्नोति खलु। 100 वर्षाणां समाप्तेः अनन्तरं सः यदि इच्छति तथापि स्थातुं न शक्नोति। तस्य आयुः अपि अल्पमेव अस्ति। यावदपि अस्ति तत्सर्वमपि जीवितम् आयुः अल्पमेव। किमुत अस्मदादि, अस्माकं सर्वेषाम् अस्मदादि दीर्घजीविका, यावदपि जीवामः कः भेदः, किं तेन। इदानीमपि अश्वत्थामा जीवति खलु। सः मृत्युं प्रार्थयति, प्राप्तुं न शक्नोति। जीवनस्य प्रयोजनमेव नास्ति, तथापि जीवति, मृत्युं प्राप्तुं न शक्नोति। अतः तेन जीवनीयम्। एवं कति सन्ति, केषाञ्चित् प्रयोजनं नास्ति, परन्तु किं, लोककल्याणार्थं वसिष्ठादयः सन्ति, कुत्रचित् स्थिताः, किं कुर्युः, मरणं प्राप्तुं न शक्यते, भवितव्यं तावत् कालम् इति। एकम् एतावत् कालं जीवनं कृत्वा अपि किं, ये भोगं कर्तुम् इच्छन्ति तेषां कृते तु यावदपि जीवनं भवतु, ते तु रात्रिः न भवतु इत्येव चिन्तयन्ति, दिनं समाप्तं न भवति इति चिन्तयन्तः कति सन्ति।
तेषां किं प्रयोजनसिद्धि? तेपि किं तथा कर्तुं शक्नुवन्ति? कदाचित् प्रकाशादिव्यवस्थां कृत्वा दिने गृहे अपि दिनं रात्रिमपि दिनमिव कर्तुं शक्नुवन्ति, परन्तु तेन किं? कदा पर्यन्तम् एवं जीवितुं शक्नुवन्ति? निद्रा तु आगमिष्यति। एकवारं यदा निद्रा आगच्छति तदा पत्नी अपि न रोचते, गच्छतु बहु निद्रा अस्ति इदानीं शयनं कर्तुम् इच्छामि। यस्य निमित्तं सम्पूर्णं जीवनं कति कति वचनानि दत्तानि तेपि पार्श्वे तिष्ठन्तु। कथम् एवम् एतं भावं सर्वमपि अत्र निवेदयन्नस्ति एषः नचिकेताः। अतः हे अन्तक, हे यमराज, तव एव तिष्ठन्तु, भवतः पार्श्वे एव एते सर्वे भवन्तु, अत्रैव भवान् मनोरञ्जनं कारयतु। सरथाः सतूर्याः इमाः सर्वाः रामाः मया नापेक्षिताः इत्यर्थः। अतः रथादयः तथा नृत्यगीते च सर्वं भवतः पार्श्वे एव भवतु इत्यर्थः इति। एवम् एतत् उक्त्वा इतोपि यमराजः अधिकं किमपि वदेत् तस्य अवसरं नचिकेता इदानीं दातुं नेच्छति। न चेत् सः इतोपि द्वित्राणि प्रश्नपत्राणि अथवा द्वित्रान् प्रश्नान् निष्कासयेत् खलु। इतोपि ईश्वरः अस्ति, इतोपि प्रलोभनं दातुं शक्नोति। इतोपि प्रलोभनं श्रोतुं नेच्छामि इति तस्य दृढाग्रहः। अतः अग्रे अपि पुनः एतेषां विषयाणां यस्मिन् विषये यमराजः उक्तवान् आसीत् तत्सर्वं सः वदन् अस्ति। कथम् एतेषां विषयाणां सामर्थ्यं बहु न्यूनम् अस्ति। एतैः विषयैः मनुष्यः कदापि तृप्तः भवितुं न शक्नोति। वयं जानीमः, अस्माकं गृहे एकः अपि पुरुषः अथवा महिला यावदपि करोतु सम्पूर्णतुष्टिः कदापि भवितुं न शक्नोति। एकस्मिन् दिने सन्तुष्टः इति वक्तुं शक्नोति, अपरस्मिन् दिने पुनः तथैव। अर्थात् अस्माकं ऋषयः महर्षयः वदन्ति, संसारे एकम् अपि जनं पूर्णतः सन्तोषयितुं सामर्थ्यम् ईश्वरस्यापि नास्ति, कस्यापि नास्ति। एतान् सर्वान् विषयान् स्वीकृत्य कः मनुष्यः सन्तुष्टः भविष्यति? तदपि अविवेकिनः निश्चयेन स्वीकुर्युः, अहं तथा नास्मि, अहम् एतत् सर्वं स्वीकृत्य किं कुर्यामि इति। इतोपि अग्रे यमराजस्य कृते अवसरम् अदत्वा नचिकेता इतोपि अग्रे वदेत्, तद् वयम् अग्रे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। महोदय धन्यवादः स्वामी। धन्यवादः स्वामी। धन्यवादः स्वामीजी, प्रणमामि। वक्तुं शक्यते वा? प्रणामः महोदय, प्रणामः। शक्यते शक्यते। संशयं प्रष्टुं शक्यते वा? आं शक्नोति। महोदय, वाहनम् इति तद् तु नियतलिङ्गः इति अहं पठितवती। तद् नपुंसकलिङ्गे एव भवति सर्वदा इति। अत्र वाहः इति तस्य व्याकरणांशः, विशेषांशः किम् उच्यते? वाहः इत्यत्र भिन्नप्रत्ययः, वाहनम् इत्यत्र भिन्नप्रत्ययः। प्रत्येकस्यापि शब्दस्य निर्माणसमये प्रत्ययाः भवन्ति। धातु तु वः एव अस्ति, परन्तु प्रत्ययभेदात् वाहः पुल्लिङ्गे अस्ति, प्रत्ययभेदात् वाहनं नपुंसके अस्ति। ल्युट् प्रत्ययः तत्र। वाहनं वहति इति कारणात्, यथा गच्छति इति गमनं, गमनसन्दर्भ गमनं तदपि ल्युट्, तथैव यथा भोजनं पठनं पठनं गमनं नयनं भोजनं इत्यादि शब्दाः सन्ति।
तथैव गत्यर्थधातुमध्ये तदन्यरीत्या भवति आमां वाहनम् इति अस्तु कृदन्तप्रयोगेषु बहवः प्रत्ययाः सन्ति। भावः, पाठः, तथा पाठपि पठनमपि। पठनं नपुंसके अस्ति भिन्नप्रत्ययात्, पाठः पुल्लिङ्गे अस्ति भिन्नप्रत्ययात्। पाठ्यते इति पाठः, पठ्यते इति पाठः, पठनं पठ्यते इति पठनं। कदाचित् कर्तरी अस्ति, कदाचित् भावे अस्ति, अतः कर्तरी ल्युट् भावे ल्युट् प्रयोगः समानं भवति। तथैव अन्यत्रापि प्रत्ययाः सन्ति, तेषां सर्वेषां प्रत्ययानां कारणात् तत्र लिङ्गपरिवर्तनं भवति। पाठः अपि अत्र नियतलिङ्गे एव अस्ति, पुल्लिङ्गे एव। भावः अपि नियतलिङ्गे एव अस्ति, वाहः अपि नियतलिङ्गे एव अस्ति। वाहमिति द्वितीयायां वक्तुं शक्नुमः, परन्तु वाहमिति प्रथमायां वक्तुं न शक्नुमः। वाहकः अपि भवति खलु महोदय? वाहकः अपि भवति, स्वार्थे भवति। तथैव अस्ति न, वह धातु एव। हाँ, वह धातु एव अस्ति, स्वार्थे वाहकः भवति। यः वहनं करोति। धन्यवादः महोदय, प्रश्नः तत्र श्वोभावाः इति श्वः अभावाः इति वा श्वः भवाः इति? अभावः अभावाः एव किल? उभयथा अपि उभयथा अपि भवितुम् अर्हति, अतः एव तादृशभावः श्वः भवति वा न भवति वा इति। स्वः भावः इति संशये स्वः भवन्ति न वा इति श्वभावः, श्वः भावः अथवा शोभावाः। अतः अत्र तु समासः अस्ति इति कारणात् श्वः अभावः येषां विषयाणां ते शोभावाः, अर्थात् ये विषयाः स्वः न भवन्ति इति द्विधा अस्ति। अत्र किमस्ति, समस्तपदमस्ति, एतस्मात् कारणात् अभावः अपि वक्तुं शक्यते, भावः अपि श्वः भावः अपि वक्तुं शक्यते। स्वामीजी, अत्र तालव्य गीतायामपि एतादृशम् अश्वत्थः इति विषये भवति किल? श्वः न भवति इति कारणेन अश्वत्थः इति। सत्यं, न श्वत्थः इति अश्वत्थः इति तत्र व्याख्यानं नास्ति। श्वः न भवति इति अश्वत्थः, स्वः न तिष्ठति इति अश्वत्थः। तथैव भवति, सन्दर्भानुसारं तत्र द्रष्टव्यं भवति। उत्तमं। किं धनेशी भगिनी किं पृष्टवती? स्वामीजी, तत्र तालव्य श स्थाने दन्त्य स अस्ति, तर्हि स्वभावः भिन्नं भवति खलु? तर्हि भवत्याः अभावः भविष्यति। स्वभावः, स्वस्य अभावः, श स भेदः, स्वविषये संशयः इति स्वभावः, तदानीं स्वभावः न भविष्यति। अतः स्वभावः। महोदय, सोमवासरे अहं किञ्चित् प्रयाणे भविष्यामि, यथाशक्यं योजयामि, यथाशक्ति योजयामि। धन्यवादः। नमस्कारः, धन्यवादः। धन्यवादः।